श्री विष्णुर्दिव्य सहस्रनाम स्तोत्र मंत्रस्य भगवान वेदव्यास ऋषि अनुष्टुप छंद परमात्मा श्री नारायण महाविष्णु देवता श्री विष्णु सहस्रनाम हवने विनियोग ध्यानम् शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। ओम यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभो विष्णवे। ओम नमो नारायणाय स्वाहा। नारायणाय नमः समस्तभूतानामादिभूताय भूतभूते अनेकरूपरूपाय विष्णवे प्रभो विष्णवे। नारायणाय स्वाहा। वैशम्पायनोवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः सन्तनवं पुनरेवाभ्यभाषत। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापि कल्परायणम् स्तुवन्तः कङ्कमरचन्तः प्राप्नुयुर्मानवः शुभम्। ॐ नमो नारायणाय स्वाहा। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। नारायणाय स्वाहा। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शतकोत्थितः। नमो नारायणाय स्वाहा। तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायं स्तुवन्नमस्यंश्च यजमानस्तमेव च। ॐ नमो नारायणाय स्वाहा। अनादिर्धनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ॐ नमो नारायणाय स्वाहा। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। ॐ नमो नारायणाय स्वाहा। ईश्वरे सर्वधर्माणां धर्मधीकतमो मतः यद्भक्त्या पुण्डरीकाख्यं स्तवेदन्ति नरः सदा। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। परमं जो महत्तेजः परमं जो महत्तपः परमं जो महद्ब्रह्म परमं यः परायणम्। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। पवित्राणं पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां चोऽप्यपिता। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् स प्रलयं यान्ति पुनरेव युगक्षये। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। ॐ नमो नारायणाय नारायणाय। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ नमो नारायणाय स्वाहा। ओम विश्वं विष्णुर्वसत्कारो भूतभव्य भवत्प्रभुः भूतकृत भूतभूतभावो भूतात्मा भूतभावना। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षत्रज्ञोऽक्षर एव च। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमन् केशवः पुरुषोत्तमः। ॐ नमो नारायणाय स्वाहा। इदं नारायणाय। सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः
संभवो भावनो भरता प्रभो प्रभुरेश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशः पद्मनाभो मनप्रभुः विश्वकर्मा मनुष्टष्टा स्थविष्ठः स्थविरोध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्तिकबुधाम पवित्रं मङ्गलं परम् ईशानः प्रणवः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावि विक्रमक्रमः अनुत्तम दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धीश्वरवादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संवितः समाः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्पगः सर्वविद्भानो विश्वक्षेरो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षस्तुवक्षुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्र चतुर्भुजः राजिष्णुर्भोजनं भुक्त्वा सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुतिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधोः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्दस्य वपुः श्रीमन्नमी आत्मा महाद्विध्रो महेश्वासो महिभरता श्रीनिवासः सतङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दगणपतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वसिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शस्ता विस्मृतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्य सत्य पराक्रमः निमेषो निमिषहस्रक्तिपाचस्पतिरुदारधीः अग्रणिर्ग्रामणिः श्रीमन्यो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राख्यः सहस्रपात् आवर्तनो निवृत्तात्मा संभृतः संप्रमर्दनः अह संवर्तको वह्निरनिरोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणो नरः असंख्यो अप्रमेयात्मा विशिष्टः शिष्टकुच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः
सागरः ओम नमो नारायणाय स्वाहा इदं नारायणाय सुभुजो दुर्धरोपाग्नि महेन्द्रो वसुदो वसुः नैकरूप बृहद्रूपः सुविभिष्टः प्रकाशनः ओम नमो नारायणाय स्वाहा इदं नारायणाय ओजस्तेजुधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः ओम नमो नारायणाय स्वाहा इदं नारायणाय अमृतांशुभुभानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः ओम नमो नारायणाय स्वाहा इदं नारायणाय भूतभव्यवन्नाथः पवनः पावनो नरः कामः कामकृतकन्तः कामः कामप्रदः प्रभुः ओम नमो नारायणाय स्वाहा इदं नारायणाय जुगादिकुजुगावरतो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्राधिरनन्दति ओम नमो नारायणाय स्वाहा इदं नारायणाय इष्टो विशिष्टः शिष्टेष्टः शिखण्डेन हुसोभृशः कृतः कृतकृतकर्ता विश्वबाहुर्महीधरः ओम नमो नारायणाय स्वाहा इदं नारायणाय अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः ओम नमो नारायणाय स्वाहा इदं नारायणाय स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेव बृहद्भानुरादिदेवः पुरन्दरः ओम नमो नारायणाय स्वाहा इदं नारायणाय अशोकस्तारणस्तारः सुरसौरिर्जनेश्वरः अनुकूलः सदाव्रतः पद्मे पद्मादिवीक्षणः ओम नमो नारायणाय स्वाहा इदं नारायणाय पद्मनाभोरविन्दाक्ष्यः पद्मगर्भः शरीरभृत् महद्विरुद्धबुद्धात्मा महाक्षो गरुडध्वजः ओम नमो नारायणाय स्वाहा इदं नारायणाय अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्ष्यन्यो लक्ष्मीवान् समितिञ्जयः ओम नमो नारायणाय स्वाहा इदं नारायणाय विक्षरो रहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानविकासनः ओम नमो नारायणाय स्वाहा इदं नारायणाय उद्भवक्षवणो देव श्रीगर्भः परमेश्वरः करणं करणं कर्ता विकर्ता गहनो गुहः ओम नमो नारायणाय स्वाहा इदं नारायणाय व्यवसायवस्थानः संस्थानः स्थानभद्रुवः परार्थे परमस्पष्टतुष्टः पुष्टः सुलक्षणः ओम नमो नारायणाय स्वाहा इदं नारायणाय रामो विराम विरजो मार्गो नयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्म धर्म विदुत्तमः ओम नमो नारायणाय स्वाहा इदं नारायणाय वैकुण्ठ पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ओम नमो नारायणाय स्वाहा इदं नारायणाय ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः ओम नमो नारायणाय स्वाहा इदं नारायणाय विस्तारस्थावरस्थानो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः ओम नमो नारायणाय स्वाहा इदं नारायणाय अनिर्भिन्नस्थविष्ठो धर्मजोपो महामखः नक्षत्रनिमिनक्षत्रि क्षमक्षामः समीहनः ओम नमो नारायणाय स्वाहा इदं नारायणाय यज्ञैज्यो महेन्द्रश्च क्रतुः सत्रं शताङ्गतिः सर्पदर्शि विमुक्तात्मा सर्वज्ञो ज्ञानवत्तमम् ओम नमो नारायणाय स्वाहा इदं नारायणाय सुकृता सुमुखा सुखमा सुघोषा सुखदा सुरोः मनोहर तक्रोधभिरबाहुर्विदारणः ओम नमो नारायणाय स्वाहा इदं नारायणाय स्वापनः स्ववशोऽप्यापि नैकात्मा नैककर्म कृत् वत्सरो वत्सरो पक्षीरत्नगर्भोधनेश्वरः ओम नमो नारायणाय स्वाहा इदं नारायणाय धर्मकृधर्मेश सुलक्षणमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः ओम नमो नारायणाय स्वाहा इदं नारायणाय भक्तिनमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूगुरुः ओम नमो नारायणाय स्वाहा इदं नारायणाय उत्तरगमतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभुद्भुक्ता कपीन्द्रो भूरिदक्षिणः नमो नारायणाय नारायणाय सोमपमृतपः सोमः
नारायणाय स्वाहा इदं नारायणाय जीवो विनयिता साक्षी मुकुंदो मित विक्रमः अंभो निधिरनंतात्मा महोदधिशयोन्तकः ॐ नमो नारायणाय स्वाहा इदं नारायणाय अजो महारः स्वाभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः ॐ नमो नारायणाय स्वाहा इदं नारायणाय महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदसाध्यक्षो महाशृङ्गः कृतान्तक्रोत् ॐ नमो नारायणाय स्वाहा इदं नारायणाय महापराह गोविन्दः सुषेण कनकाङ्गदे उइहो गभीरो गहन गुप्तश्चक्रगदाधरः ॐ नमो नारायणाय स्वाहा इदं नारायणाय यथास्पङ्गुजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो पार्णो वृक्षः पुष्पराक्षो महामनाः ॐ नमो नारायणाय स्वाहा इदं नारायणाय भगवान् भगवानन्दि वनमाळी हरायुधः आदित्यो ज्योतिरादित्यः सैश्वरगति सप्तमः ॐ नमो नारायणाय स्वाहा इदं नारायणाय सुधन्वा खण्ड परशुर्दारुणो द्रविणप्रदाः दिविस्मृक् सर्वदृग्व्यासो वाचस्पतिरजो निजः ॐ नमो नारायणाय स्वाहा इदं नारायणाय त्रिसाम सामवः साम निर्पाणं भेषजं भिषाक संन्यास कृच्छमः सन्तो निष्ठा सन्ति परायणम् ॐ नमो नारायणाय स्वाहा इदं नारायणाय शुभाङ्गः सन्तुतः स्रष्टा कुमुदः कुवलेशयः गृहीतो गोपतिर्गुप्ता वृषभाक्षो वृषप्रियः ॐ नमो नारायणाय स्वाहा इदं नारायणाय अनिवर्तिर्वृत्तात्मा संक्षिप्ताख्यमकुच्छिवः श्रीवत्सवक्ष्या श्रीवास श्रीवती श्रीमताङ्गरः ॐ नमो नारायणाय स्वाहा इदं नारायणाय श्रीदास श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः ॐ नमो नारायणाय स्वाहा इदं नारायणाय स्वच्छा स्वङ्गहतानन्दो नन्दिभ्योर्गिरिगणेश्वरः विजितात्मा विधीयात्मा सत्कीर्तिश्चिन्न संशयः ॐ नमो नारायणाय स्वाहा इदं नारायणाय उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः ॐ नमो नारायणाय स्वाहा इदं नारायणाय अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नामितविक्रमः ॐ नमो नारायणाय स्वाहा इदं नारायणाय कालनेमिनिः वीरः शौरिशूरचनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः ॐ नमो नारायणाय स्वाहा इदं नारायणाय कामदेव कामपाल कामिकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरनन्तो धनञ्जयः नमो नारायणाय स्वाहा इदं नारायणाय ब्रह्मण्यो ब्रह्मकुतु ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविति ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः ॐ नमो नारायणाय स्वाहा इदं नारायणाय महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महाजज्ञा महाजज्ञो महाहविः ॐ नमो नारायणाय स्वाहा इदं नारायणाय स्तव्यः स्तव प्रियः स्तोत्रं स्तुतिस्तोतारण प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः ॐ नमो नारायणाय स्वाहा इदं नारायणाय मनोजवस्तीर्थकरो वसुरेता वसुप्रदाः वसुप्रदो वासुदेवो वसुमनाहविः ॐ नमो नारायणाय स्वाहा इदं नारायणाय सद्गतिः सद्गुतिः सत्ता सद्भूतिः सत्परायणाः सुरसेनुरनुश्रेष्ठः सन्निवास सुजामुनाः ॐ नमो नारायणाय स्वाहा इदं नारायणाय भूतवासु वासुदेव सर्वासुरयो नराः दर्पः दर्पदो दृप्तो दुर्धरथा पराजितः ॐ नमो नारायणाय स्वाहा इदं नारायणाय विश्वमूर्तिर्महामूर्तिर्दिक्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः ॐ नमो नारायणाय स्वाहा इदं नारायणाय एकोनैकः सवः कः किञ्चित्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः ॐ नमो नारायणाय स्वाहा इदं नारायणाय
सुवर्ण वर्णो हेमांगो बरंगश्चंदनांगदे विरह विषमः शून्य घुताशीरज्जलश्चलः ओम नमो नारायणाय स्वाहा इदं नारायणाय अमानि मानदोन्मान्यो लोकस्वामी लोकधृक् सुमेधा मेधदो धन्यः सत्यमेधाधराधरः ओम नमो नारायणाय स्वाहा इदं नारायणाय तेजो वृषोदितिधरः सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः ओम नमो नारायणाय स्वाहा इदं नारायणाय चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकवान् ओम नमो नारायणाय स्वाहा इदं नारायणाय समावर्ति निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः ओम नमो नारायणाय स्वाहा इदं नारायणाय शुभांगो लोकसारंगः स्तन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः ओम नमो नारायणाय स्वाहा इदं नारायणाय उद्भव सुंदरः सुन्दररत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी ओम नमो नारायणाय स्वाहा इदं नारायणाय सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः ओम नमो नारायणाय स्वाहा इदं नारायणाय कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलाः अमृता सुमृतवपुः सर्वज्ञः सर्वतोमुखः ओम नमो नारायणाय स्वाहा इदं नारायणाय सुलभः सुब्रतः सिद्धः शत्रुजित् शत्रुतापनाः न्यग्रधुदुम्बरस्वत्थश्चानुबन्ध्रनिषूदनः ओम नमो नारायणाय स्वाहा इदं नारायणाय सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनाः अमूर्तिरनघुवचिन्तु भयकृत भयनाशनः ओम नमो नारायणाय स्वाहा इदं नारायणाय अनुबृहद्भुसः स्थूलगुणभुर्निर्गुणो महान् अद्भुतः सुकृतः स्वस्यः प्राग्वंशो वंशवर्धनः ओम नमो नारायणाय स्वाहा इदं नारायणाय भारभूत्कथितो योगी योगी सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः ओम नमो नारायणाय स्वाहा इदं नारायणाय धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः ओम नमो नारायणाय स्वाहा इदं नारायणाय सत्त्ववान् सत्तिकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियकृतवृत्तिवर्धनः ओम नमो नारायणाय स्वाहा इदं नारायणाय विहाय सगतिर्ज्योतिः सुरुचिरुत विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः ओम नमो नारायणाय स्वाहा इदं नारायणाय अनन्तहुतबुधभोक्ता सुखदो नैकचुग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः ओम नमो नारायणाय स्वाहा इदं नारायणाय सनातनतमः कपिलः कपिरव्ययः स्वस्तितः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः ओम नमो नारायणाय स्वाहा इदं नारायणाय अरौद्रः कुण्डले चक्रे विक्रमजितः शासनः सप्तातिगः सप्तसः शिशिरः सर्परेकरः ओम नमो नारायणाय स्वाहा इदं नारायणाय अक्रूरः पिशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमभीतभयः पुण्यश्रवणकीर्तनः ओम नमो नारायणाय स्वाहा इदं नारायणाय उत्तारणो दुष्कृतिः पुण्यतुः स्वप्ननाशनः विरहारक्षण सन्तो जीवनः पर्यवस्थितः ओम नमो नारायणाय स्वाहा इदं नारायणाय अनन्तरूपनन्तस्त्रिजितमन्यरुभयापः चतुरस्रोगभीरात्मा विदिशोऽप्यादिशो दिशः ओम नमो नारायणाय स्वाहा इदं नारायणाय अनादि भूर्भुवलक्ष्मीः सुवीरोर्चिराङ्गदाः जनन जन जन मातिर्भीमो भीम पराक्रमः ओम नमो नारायणाय स्वाहा इदं नारायणाय आधारणीयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्रणदः प्रणवः प्रणः ओम नमो नारायणाय स्वाहा इदं नारायणाय प्रमाणं प्राणनिलयः प्रणभुत्प्रणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः ओम नमो नारायणाय स्वाहा इदं नारायणाय भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः ओम नमो नारायणाय
नारायणाय स्वाहा इदं नारायणाय यज्ञभृज्यज्ञ कृज्यज्ञ यज्ञभुज्यज्ञ साधना यज्ञात कृज्यज्ञ गुह्यमन्नमन्नाद एव च ॐ नमो नारायणाय स्वाहा इदं नारायणाय आत्मयोनिः स्वयं जातु वैखानः सामगायनः देवकी नन्दनः स्रष्टा किलिसः पापनाशनः ॐ नमो नारायणाय स्वाहा इदं नारायणाय शङ्खभृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः